एकादशस्कन्धः अतः पञ्चमोऽध्यायः। राज उवाच भगवन्तं हरिं प्रायो न भजन्ति आत्मवित्तमाः। तेषामशान्तकामानां का निष्ठा विजितात्मनाम्। भगवन्तं हरिप्रायो न भजन्ति आत्मवित्तमाः तेषामशान्तकामानां का निष्ठा विदितात्मनाम्। उवाच बाहुरुपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो जग्गिरे वर्णागुणैः विप्रादयः पृथक्। पुरुषस्याश्रमैः सह चत्वारो जग्गिरे वर्णागुणैः विप्रादयः पृथक्। येषां पुरुषं साक्षादात्मप्रभवमीश्वरम्। येषां पुरुषं साक्षादात्मप्रभवमीश्वरम्। येषां पुरुषं साक्षात् आत्मप्रभवमीश्वरम्। न भजन्ति अवजानन्ति स्थानाद्द्रष्टा पतन्त्यधः। अवजानन्ति स्थानाद्द्रष्टा भजन्ति अजानन्ति स्थानाद्द्रष्टा पतन्त्यधः। येषां पुरुषं साक्षात् आत्मप्रभवमीश्वरम्। न भजन्ति अवजानन्ति स्थानाद्द्रष्टा पतन्त्यधः। दूरे हरिकथा केचित् दूरे च अच्युतकीर्तनाः। प्रियशूद्रादयश्चैवेतेऽनुकम्प्या भवादृशाम्। पुत्रो राजन्यवैश्यौ च हरेः प्राप्ता पदान्तिकम्। भूतेन जन्मनाथापि मुह्यन्ति आम्नायवादिनः। आम्नायवादिनः कर्मण्यको विदास्तब्धा मूर्खाः पण्डितमानिनः। वदन्ति चाटुकान् मूढाय यामाध्यागिरोत्सुकाः। घोरसङ्कल्पाः कामुकाः हिमन्यवः।
माम्बिका मानिनः पापा विहसन्ति अच्युतः प्रियान् नाभिकामानिनः पापा विहसन्ति अच्युतप्रियान् नाभिकामानिनः पापा विहसन्ति अच्युतप्रियान् नाभिकामानिनः पापा विहसन्ति अच्युतप्रियान् अदन्तिते अन्योन्यमुपासितः स्त्रियो वदन्तिते अन्योन्यमुपासितस्त्रियो पुण्यफलेषु चाशिषः यजन्ति असृष्टानविधानदक्षिणम् यज्ञैः परं घ्रन्ति पशून तत्विदः या विभूत्याभिजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा यागस्मयेन अन्धधियः सहीश्वरान् यागस्मयेन अन्धधियः सहीश्वरान् ततोऽवमन्यन्ति हरिप्रियान् खलाः शश्वत्तनुभृत्स्वस्थितम् यथाकमात्मानमभीष्टमीश्वरम् हेतोपगीतं च न शृण्वते बुधा रथाना प्रवदन्ति वार्तया लोके व्यवायामिषमध्यसेवा नित्यास्तु जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञसुराग्रहैरासु निवृत्तिरिष्टा धनं च धर्मैकफलं यतो वै ज्ञानं स विज्ञानमनुः प्रशान्ति
युज्यन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यम् यद्घ्राणभक्षो विहितः सुरायाः तथा पशोरालभनं न हिंसा एवं व्यवायः प्रजया नरत्या विशुद्धं न विदुस्वधर्मम् हेतु अनेवं विदो सन्तस्तब्धा सदभिमानिनः पशून् द्रुह्यन्ति विश्रब्दाः प्रेत्य खादन्ति ते च तान् वितन्तः परकायेषु स्वात्मानं हरिमीश्वरम् मृतके सानुबन्धेऽस्मिन् बद्धस्नेहा पतन्त्यदः एकैवल्यम् असम्प्राप्ता ये चातीताश्च मूढताम् त्रैवर्गिका ह्यक्षिणिकात्मानं घातयन्ति ते एत आत्महनो शान्ता ज्ञाने ज्ञानमानिनः क्रीडन्ति अकृतकृत्या वै कालत्वस्तमनोरथाः विद्वात्यायासरचिता गृहापत्यसुहृच्छ्रियः तमो विशन्ति अनिच्छन्तो वासुदेव पराङ्मुखाः
नमामिषन्ति अनिच्छन्दा वासुदेववरामुखा राजोवाच तस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः तस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः तस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः नाम्ना वाकेन विधिना पूज्यते तदिहोच्यताम् नाम्ना वाकेन विधिना पूज्यते तदिहोच्यताम् नाम्ना वाकेन विधिना पूज्यते तदिहोच्यताम् तस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः नाम्ना वाकेन विधिना पूज्यते तदिहोच्यताम् श्री हरये नमः श्री हरये नमः श्री हरये